అమ్మ నాన్న అనాథల పుణ్యక్షేత్రం. वर्धनमुर्वार्कमिव वन्दनात् मृत्योर्मुक्षे शुभतिरौ श्रीमान् श्रीमदः गोत्रोद्भवस्य श्रीवत्सलगोत्रोद्भवस्य सुधाकरनामधेयस्य उमादेवी नाम्ने साई कमलाकरनामधेयस्य संशट्लगोत्रोद्भवस्य गौतम सुरेन्द्रनामधेयस्य शरण्या नाम्ने पगिडबालगोत्रोद्भवस्य शिवकृष्णानामधेयस्य साईश्रीनामधेयस्य सह कुटुम्बानामस्माकं सकल क्षेमस्थैर्य धैर्य विजय वीर्य भयाय ऐश्वर्यावृद्ध्यर्थं धर्मारिष्टकाम मोक्ष चतुर्विध फलपुरुषार्दिष्टकाम्यार्थमनोवाञ्छाफलसिद्ध्यर्थं सोमनाथ ज्योतिर्लिंगेश्वर स्वामी देवता प्रत्येक अभिषेकार्चन पूजां च करिष्ये। ॐ नमो भगवते रुद्राय। नमस्ते अस्तु धन्वणे बाहुभ्यामुदते नमः। शिवाशरव्याय तवतयानो रुद्रमृडया तयानस्तनुवासिन्तमया गिरिशन्तापिचाकशेः शिवाङ्गिरित्रतां गुरुमाहिगुं सेहि पुरुषं जगतो यधानः सर्वमिज्जगदयक्ष्मगुं सुमना असतो अहेगुश्च सर्वान् जिम्भयन् सर्वा आश्चयातु धान्यः ये चेमागुं रुद्राभिधो दिक्षुः असव्यो वसर्पतनीलग्रीवो विलोहिरः उतैनं विश्वाभूतानि सुदृष्टो मृडयातिनः अधो ये यस्य सत्त्वानोऽहं तेभ्यो करं नमः। याश्चरेयस्तैषवपराता भगवो वपा निशीर्य शल्यानामुखा शिवो नः सुमना भव अणेशन्नस्येषव आभुरस्य निषङ्गतिः तयास्मान् विश्वदस्मयक्ष्मया परिर्भुजा उभाभ्यामुदते नमो बाहुभ्यां तव धन्वणे अधो यैषुधिस्तवारे यस्मन्निधेहितो त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय ॐ शान्ति शान्ति। हर हर महादेव हर हर महादेव हर हर महादेव। ॐ नमः शिवाय ॐ नमः शिवाय। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विवास्परे पुण्डरीकाक्षं सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीमन्महा सोमनाथ ज्योतिर्लिंगेश्वर। हर नमः पार्वतीपतये हर हर महादेव। शिवार्पणमस्तु। श्रुतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठते शतमनन्तं भवति शतमैश्वर्यं भवति शतमृषितं दीर्घमायु श्रीमन्महादेवताभ्यो नमो नमः। दीर्घसुमङ्गलभूष्टकाम्यार्थमनोवाञ्छा फलसिद्धिरस्तु परमेश्वरनुग्रहफलसिद्धिद्वारा आयुरारोग्यैश्वर्यावृद्धिरस्तु मनोवाञ्छा फलसिद्धिरस्तु तथास्तु। నా పేరు పట్నాన సుధాకర్. మేము ఆస్మాన్ గార్డ్ హైదరాబాద్ నియర్ దిల్సుఖ్నగర్ దగ్గర నుంచి వచ్చాము. ఈరోజు మా పెళ్లి రోజు సందర్భంగా ఈ అమ్మా నాన్న అనాథాశ్రమంకి వచ్చాము. అమ్మా నాన్న అనాథాశ్రమంలో శివుడి అభిషేకం చేశారు. దాని తర్వాత ఆశ్రమంకి వెళ్ళాము. మేము వెళ్ళే టైంకి వాళ్ళందరూ భోజనాలు చేస్తున్నారు. లేడీస్ జెంట్స్ కూడా ఒక దగ్గర 500-600 మెంబర్స్ ఉండొచ్చు. సో అనాథాశ్రమం కూడా బాగుంది. వాళ్ళకి పెట్టే ఫుడ్ కూడా చాలా బాగుంది, మాకు చాలా నచ్చింది. మేము ఇక్కడ అమ్మ నాన్న ఆశ్రమంకి వచ్చామండి. ఇక్కడ అంతా బాగా నీట్గా ఉంది, చాలా బాగా సర్వీస్ చేస్తున్నారు. మా బిల్డింగ్ కూడా బాగుంది, అంత చాలా బాగా మెయింటైన్ చేస్తున్నారు, సేవ బాగా చేస్తున్నారు. మాకు చాలా బాగా నచ్చింది, మాకు మంచిగా అనిపించింది. డొనేషన్ ఇవ్వడానికి వచ్చాము. అమ్మా నాన్న అనాథల పుణ్యక్షేత్రం.